ओम श्री गणेशाय नमः। अथ श्री गणपत्यथर्वशीर्षम्। हरि ओम। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः। त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते। सर्वं जगदिदं तत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मां। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः। सहसा गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता। ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीमहागणपतिकवच श्रीमहागणपतये नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीगुरुभ्यो नमः। श्रियं गणपतिं दुर्गां वटुकं शिवमच्युतं ब्रह्माणं गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वमवासनमगोचरं रक्तशुक्लप्रभामिश्र मतर्क्यं त्रैपुरं महः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः।
अस्मत् श्री गुरुपादुकाभ्यो नमः। श्री शिवाय नमः। ओम वागीशाद्याः सुमनसः सर्वार्थानुपक्रमे यं नत्वा कृतकृत्याः शुस्तं नमामि गजाननम्। अगजानन पदमार्कं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुरुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरमुवा तस्मै नमो विघ्नविनायकाय। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये। श्रीपार्वत्युवाच ओं मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वरम् इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभम् तद्वदस्य दया सिन्धो कृपया मम शङ्कर। श्री ईश्वर उवाच शृणुदेवी महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिमेकभावः पितामहः। कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थकाममोक्ष्यार्थे विनियोगः प्रकीर्तितः। श्रीमहागणपतये नमः। ओमस्य श्रीमहागणपतिकवचस्तोत्रमहामन्त्रस्य श्रीमहेश्वर ऋषिः विराट छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रसाद सिद्ध्यर्थे धर्मार्थकाममोक्ष चतुर्विध परस्पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ओम गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामन्त्रो सर्वदेव नमस्कृतः। ओम श्रीं ह्रीं क्लीं मे च वन्दनं ग्लौं गं गणपतये हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसुबीजाक्षरो मन्त्रो वह्निजायात्मकस्तथा सर्वाङ्गं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिरिगणपति चैवावर वर वरद सर्वलोकं तथा पातु मूलाधारनियतं मे वशमानय स्वाहा। षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलपदः पातु मां परितो देवः सर्वधर्मसमावृतः। ह्रीं गं ह्रीमं सर्वटङ्गं पातु श्रीमहागणपतये वह्निजायात्मको मन्त्रो द्वादशाक्षरसंयुतः। राजद्वारे जले मध्ये शून्ये गेहे श्मशानके महागणपतिः पातु सर्वशत्रुनिबर्हणः। ह्रीं गं श्रीं वशमानय द्वयेन समाद्यतः। दशाक्षरो महामन्त्रो सर्वकार्येषु रक्ष्यतु। गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः। दशाक्षरो मन्त्रराजो दशदिक्षु सदावतु। ॐ वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। ॐ वक्रतुण्डाय हुं च पातु मे नृहमेधयोः। ॐ ग्रं नमः पातु नित्यं देववर्णात्मको मनुः। सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च
सर्वमाशु समालभेत् सकृद्वायस्तु पठति कवचं देवदुर्लभम् सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यन्ति न संशयः रामोऽपि कवचं धृत्वा जघानाशु निशाचरान् धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः इन्द्रोमरावतीं लब्ध्वा पठनात् कवचस्य तु देवनामाधिपत्यं वै तथा वापो महेश्वरी सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारं तनुते रुद्रो यहमेव न संशयः भजेद्विरूपं कवचं धारयेद्भक्तितः परं यम यम चिन्तयते लोके तम तम प्राप्नोति सर्वदा गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगे योगपतिर्यथा न देयं परशिष्येभ्यो देयं शिष्येभ्येव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशि पुत्रायुः कीर्तिसम्पदः शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्यत कवचं शीघ्रसिद्धिप्रदं भवेत् एतत् कवचमज्ञात्वा यो जपेच्च गणाधिपं दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात् ज्ञात्वा तु कवचं यो वै जपेद् भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेन्नित्यं नियन्त्रितः सर्वान् कामान् समादाद्य गणेशस्य प्रियो भवेत् हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मां गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः
सहसा गणेश विद्या गणक ऋषि निश्चित गायत्री छंदः गणपतिर्देवता ओम गंगणपतये नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमंकुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्तांगं रक्तपुष्पैः सुपूजितं भक्तानुकंपिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलंबोदराय एकदंताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री महागणपति कवच श्री महागणपतये नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीगुरुभ्यो नमः। श्रियं गणपतिं दुर्गां वटुकं शिवमच्युतं ब्रह्माणं गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वमवासनमगोचरं रक्तशुक्लप्रभामिश्र मतर्क्यं त्रैपुरं महः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरोन्मीलितं येन तस्मै श्रीगुरवे नमः। अस्मत्श्रीगुरुपादुकाभ्यो नमः। श्री शिवाय नमः। ओम वागीशाद्याः सुमनसः सर्वार्थानुपक्रमे यं नत्वा कृतकृत्याः शुस्तं नमामि गजाननम्। अगजानन पदमार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुरुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विघ्नविनायकाय। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये। श्रीपार्वत्युवाच ओं मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वरम् इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्य दया सिन्धो कृपया मम शङ्कर। श्री ईश्वर उवाच शृणुदेवी महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिमेकभावः पितामहः। कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थकाममोक्ष्यार्थे विनियोगः प्रकीर्तितः। श्रीमहागणपतये नमः। ओमस्य श्रीमहागणपतिकवचस्तोत्रमहामन्त्रस्य श्रीमहेश्वर ऋषिः विराट छन्दः
श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रसादसिद्ध्यर्थे परमार्थकाममोक्ष चतुर्विधफलस्पुरुषार्थसिद्ध्यर्थे जपे विनियोगः। ॐ गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामन्त्रो सर्वदेव नमस्कृतः। ॐ श्रीं ह्रीं क्लीं मे च वन्दनं ग्लौं गं गणपतये हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसुबीजाक्षरो मन्त्रो वह्निजायात्मकस्तथा सर्वाङ्गं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिरिगणपति चैवावर वर वरद सर्वलोकं तथा पातु मूलाधारनियतं मे वशमानय स्वाहा। षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलपदः पातु मां परितो देवः सर्वधर्मसमावृतः। ह्रीं गं ह्रीं सर्वटङ्गं पातु श्रीमहागणपतये वह्निजायात्मको मन्त्रो द्वादशाक्षरसंयुतः राजद्वारे जले मध्ये शून्ये गेहे श्मशानके महागणपतिः पातु सर्वशत्रुनिबर्हणः। ह्रीं गं श्रीं वशमानय द्वयेन समाद्यतः दशाक्षरो महामन्त्रो सर्वकार्येषु रक्ष्यतु। गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः दशाक्षरो मन्त्रराजो दशदिक्षु सदावतु। ॐ वक्रतुण्डाय नमः पातु मां दुर्गमेषु च हुं वक्रतुण्डाय हुं च पातु मे नृहमेधयोः। ॐ ग्रं नमः पातु नित्यं देववर्णात्मको मनुः सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमाशु समालभेत्। सकृद्वायस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यन्ति न संशयः। रामोऽपि कवचं धृत्वा जघानाशु निशाचरान् धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रोमरावतीं लब्ध्वा पठनात् कवचस्य तु देवनामाधिपत्यं वै तथा वापो महेश्वरी। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारं तनुते रुद्रो यहमेव न संशयः। भजेद्विलरूपं कवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोके तं तं प्राप्नोति सर्वदा। गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगे योगपतिर्यथा। न देयं परशिष्येभ्यो देयं शिष्येभ्येव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं। तस्य नश्यन्ति देवेशि पुत्रायुः कीर्तिसम्पदः शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्यत कवचं शीघ्रसिद्धिप्रदं भवेत्। एतत् कवचमज्ञात्वा यो जपेच्च गणाधिपं दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात्। ज्ञात्वा तु कवचं यो वै जपेद् भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेन्नित्यं नियन्त्रितः। सर्वान् कामान् समादाद्य गणेशस्य प्रियो भवेत्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि
त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधारात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमां गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता संधिः सहसा गणेश विद्या गणकऋषिः निश्चितगायत्री छन्दः गणपतिर्देवता ओम गंगणपतये नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमंकुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्तांगं रक्तपुष्पैः सुपूजितं भक्तानुकंपिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलंबोदराय कदंताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री महागणपति कवच श्री महागणपतये नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीगुरुभ्यो नमः। श्रियं गणपतिं दुर्गां वटुकं शिवमच्युतं ब्रह्माणं गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वमवासनमगोचरं रक्तशुक्लप्रभामिश्र मतर्क्यं त्रैपुरं महः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अस्मत्श्रीगुरुपादुकाभ्यो नमः। श्रीशिवाय नमः। ॐ वागीशाद्याः सुमनसः सर्वार्थानुपक्रमे यं नत्वा कृतकृत्याः शुस्तं नमामि गजाननम् अगजाननपदमार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे।
अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुरुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरमुवा तस्मै नमो विघ्नविनायकाय। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये। श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्य दया सिन्धो कृपया मम शङ्कर। श्री ईश्वर उवाच शृणुदेवी महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिमेकभावः पितामहः। कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थकाममोक्ष्यार्थे विनियोगः प्रकीर्तितः। श्रीमहागणपतये नमः। ओमस्य श्रीमहागणपतिकवचस्तोत्रमहामन्त्रस्य श्रीमहेश्वर ऋषिः विराट छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रसाद सिद्ध्यर्थे धर्मार्थकाममोक्ष चतुर्विध फलस्पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ओम गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामन्त्रो सर्वदेव नमस्कृतः। ओम श्रीं ह्रीं क्लीं मे च वन्दनं ग्लौं गं गणपतये हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसुबीजाक्षरो मन्त्रो वह्निजायात्मकस्तथा सर्वाङ्गं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिरिगणपति चैवावर वरवरद सर्वलोकं तथा पातु मूलाधारनियतं मे वशमानय स्वाहा। षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलपदः पातु मां परितो देवः सर्वधर्मसमावृतः। ह्रीं गं ह्रीमं सर्वटङ्गं पातु श्रीमहागणपतये वह्निजायात्मको मन्त्रो द्वादशाक्षरसंयुतः। राजद्वारे जले मध्ये शून्ये गेहे श्मशानके महागणपतिः पातु सर्वशत्रुनिबर्हणः। ह्रीं गं श्रीं वशमानय द्वयेन समाद्यतः। दशाक्षरो महामन्त्रो सर्वकार्येषु रक्ष्यतु। गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः। दशाक्षरो मन्त्रराजो दशदिक्षु सदावतु। ॐ वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। ॐ वक्रतुण्डाय हुं च पातु मे नृहमेधयोः। ॐ ग्रं नमः पातु नित्यं देववर्णात्मको मनुः। सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमाशु समालभेत्। सकृद्वायस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यन्ति न संशयः। रामोऽपि कवचं धृत्वा जघानाशु निशाचरान्
धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः इन्द्रोमरावतीं लब्ध्वा पठनात् कवचस्य तु देवनामाधिपत्यं वै तथा वापो महेश्वरी सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारं तनुते रुद्रो यहमेव न संशयः भजेद्विलरूपं कवचं धारयेद्भक्तितः परं यम यम चिन्तयते लोके तम तम प्राप्नोति सर्वदा गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगे योगपतिर्यथा न देयं परशिष्येभ्यो देयं शिष्येभ्येव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशि पुत्रायुः कीर्तिसम्पदः शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्यत कवचं शीघ्रसिद्धिप्रदं भवेत् एतत् कवचमज्ञात्वा यो जपेच्च गणाधिपं दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात् ज्ञात्वा तु कवचं यो वै जपेद् भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेन्नित्यं नियन्त्रितः सर्वान् कामान् समादाद्य गणेशस्य प्रियो भवेत्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मां गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता संधिः सहसा गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता ओम गंगणपतये नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमंकुशधारिणं रदं च वरदं हस्तैर्
बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय कदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीमहागणपतिकवचम् श्रीमहागणपतये नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीगुरुभ्यो नमः। श्रियं गणपतिं दुर्गां वटुकं शिवमच्युतं ब्रह्माणं गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वमवासनमगोचरं रक्तशुक्लप्रभामिश्र मतर्क्यं त्रयपुरं महः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अस्मत्श्रीगुरुपादुकाभ्यो नमः। श्री शिवाय नमः। ओम वागीशाद्याः सुमनसः सर्वार्थानुपक्रमे यं नत्वा कृतकृत्याः शुस्तं नमामि गजाननम् अगजानन पदमार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुरुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरमुवा तस्मै नमो विघ्नविनायकाय। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये। श्रीपार्वत्युवाच ओं मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वरम् इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्य दया सिन्धो कृपया मम शङ्कर। श्री ईश्वर उवाच शृणु देवी महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टि मेकभावः पितामहः। कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थकाममोक्ष्यार्थे विनियोगः प्रकीर्तितः। श्रीमहागणपतये नमः। ओमस्य श्रीमहागणपतिकवचस्तोत्रमहामन्त्रस्य श्रीमहेश्वर ऋषिः विराट छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रसाद सिद्ध्यर्थे धर्मार्थकाममोक्ष चतुर्विध फलस्पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ओम गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामन्त्रो सर्वदेव नमस्कृतः। ओम श्रीं ह्रीं क्लीं मे च वन्दनं ग्लौं गं गणपतये हृदयं
वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय वसुबीजाक्षरो मन्त्रो वह्निजायात्मकस्तथा सर्वाङ्गं मे सदा पातु सर्वदेव सुपूजितः ह्रीं विरितिरिगणपति चैवावर वरवरद सर्वलोकं तथा पातु मूलाधारनियतं मे वशमानय स्वाहा षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलपदः पातु मां परितो देवः सर्वधर्मसमावृतः ह्रीं गं ह्रीमं सर्वटङ्गं पातु श्रीमहागणपतये वह्निजायात्मको मन्त्रो द्वादशाक्षरसंयुतः राजद्वारे जले मध्ये शून्ये गेहे श्मशानके महागणपतिः पातु सर्वशत्रुनिबर्हणः ह्रीं गं श्रीं वशमानय द्वयेन समाद्यतः दशाक्षरो महामन्त्रो सर्वकार्येषु रक्ष्यतु गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः दशाक्षरो मन्त्रराजो दशदिक्षु सदावतु ॐ वक्रतुण्डाय नमः पातु मां दुर्गमेषु च ॐ वक्रतुण्डाय हुं च पातु मे नृहमेधयोः ॐ ग्रं नमः पातु नित्यं देववर्णात्मको मनुः सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमाशु समालभेत् सक्रद्वायस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यन्ति न संशयः रामोऽपि कवचं धृत्वा जघानाशु निशाचरान् धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः इन्द्रोमरावतीं लब्ध्वा पठनात् कवचस्य तु देवनामाधिपत्यं वै तथा वापो महेश्वरी सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारं तनुते रुद्रो यहमेव न संशयः भजेद्विलरूपं कवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोके तं तं प्राप्नोति सर्वदा गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगे योगपतिर्यथा न देयं परशिष्येभ्यो देयं शिष्येभ्येव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशि पुत्रायुः कीर्तिसम्पदः शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्यत कवचं शीघ्रसिद्धिप्रदं भवेत् एतत् कवचमज्ञात्वा यो जपेच्च गणाधिपं दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात् ज्ञात्वा तु कवचं यो वै जपेद् भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेन्नित्यं नियन्त्रितः सर्वान् कामान् समादाद्य गणेशस्य प्रियो भवेत् हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात्
अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधारात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ अनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता संधिः सहसा गणेश विद्या गणक ऋषिः निश्चित गायत्री छंदः गणपतिर्देवता ओम गंगणपतये नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमंकुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्तांगं रक्तपुष्पैः सुपूजितं भक्तानुकंपिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलंबोदराय कदंताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री महागणपति कवच श्री महागणपतये नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीगुरुभ्यो नमः। श्रियं गणपतिं दुर्गां वटुकं शिवमच्युतं ब्रह्माणं गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वमवासनमगोचरं रक्तशुक्लप्रभामिश्र मतर्क्यं त्रैपुरं महः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अस्मत्श्रीगुरुपादुकाभ्यो नमः। श्री शिवाय नमः। ओम वागीशाद्याः सुमनसः सर्वार्थानुपक्रमे यं नत्वा कृतकृत्याः शुस्तं नमामि गजाननम् अगजानन पदमार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुरुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां
दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरमुवा तस्मै नमो विघ्नविनायकाय। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये। श्रीपार्वत्युवाच ओं मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर। इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्य दया सिन्धो कृपया मम शङ्कर। श्री ईश्वर उवाच शृणु देवी महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिमेकभावः पितामहः। कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थकाममोक्ष्यार्थे विनियोगः प्रकीर्तितः। श्रीमहागणपतये नमः। ओमस्य श्रीमहागणपतिकवचस्तोत्रमहामन्त्रस्य श्रीमहेश्वर ऋषिः विराट छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रसाद सिद्ध्यर्थे धर्मार्थकाममोक्ष चतुर्विध परस्पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ओम गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामन्त्रो सर्वदेव नमस्कृतः। ओम श्रीं ह्रीं क्लीं मे च वन्दनं ग्लौं गं गणपतये हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसुबीजाक्षरो मन्त्रो वह्निजायात्मकस्तथा सर्वाङ्गं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिरिगणपति चैवावर वर वरद सर्वलोकं तथा पातु मूलाधारनियतं मे वशमानय स्वाहा। षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतः। ह्रीं गं ह्रीमं सर्वटङ्गं पातु श्रीमहागणपतये वह्निजायात्मको मन्त्रो द्वादशाक्षर संयुतः। राजद्वारे जले मध्ये शून्ये गेहे श्मशानके महागणपतिः पातु सर्वशत्रुनिबर्हणः। ह्रीं गं श्रीं वशमानय द्वयेन समाद्यतः। दशाक्षरो महामन्त्रो सर्वकार्येषु रक्ष्यतु। गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः। दशाक्षरो मन्त्रराजो दशदिक्षु सदावतु। ॐ वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। ॐ वक्रतुण्डाय हुं च पातु मे नृहमेधयोः। ॐ ग्रं नमः पातु नित्यं देववर्णात्मको मनुः। सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमाशु समालभेत्। सकृद्वायस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यन्ति न संशयः। रामोऽपि कवचं धृत्वा जघानाशु निशाचरान् धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रोमरावतीं लब्ध्वा पठनात् कवचस्य तु देवनामाधिपत्यमुवै तथा वापो महेश्वरी। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारं तनुते रुद्रो यहमेव न संशयः। भजेद्विलरूपं कवचं धारयेद्भक्तितः परं
यम यम चिन्तयते लोके तम तम प्राप्नोति सर्वदा गंधर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगे योगपतिर्यथा न देयं परशिष्येभ्यो देयं शिष्येभ्येव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशि पुत्रायुः कीर्तिसम्पदः शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्यत कवचं शीघ्रसिद्धिप्रदं भवेत् एतत् कवचमज्ञात्वा यो जपेच्च गणाधिपं दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात् ज्ञात्वा तु कवचं यो वै जपेद् भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेन्नित्यं नियन्त्रितः सर्वान् कामान् समादाद्य गणेशस्य प्रियो भवेत्।